श्रीदामोदराष्टकम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायनपरं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायनपरं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायनपरं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं। तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य। नवनीतं च भुञ्जयन्। मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः। नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं। तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं। भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं। मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये। मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। ऋङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः। पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन्। मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः। नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं। तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं। भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं। मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये। मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। ऋङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः। पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन्। मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः। नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं। तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं। भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं। मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। ऋङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। ऋङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। ऋङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलोखलेन सम्बद्ध उदरेऽपि च बन्धनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमलार्जुनयोत्पाट्य नलकुवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। रिङ्गयं च समागच्छन् नङ्गणे यशोदाग्रतः पालायन परं देवं दामोदरं नमाम्यहम्। उलोखलोपर्यारुह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकम्। तेन तं संस्मरेन्नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ति भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धनिर्मुक्ता यान्ति तं परमं पदम्। श्री स्वामी उमेश्वरानन्दतीर्थ विरचितं दामोदराष्टकं श्री दामोदरार्पणमस्तु।